श्री गुरुभ्यो नमः। श्री पद्मपुराणांतर्गतं श्रीमद्वेदव्यास विरचितं दामोदराख्यस्य श्रीकृष्णस्य स्तोत्रमिदं दामोदराष्टकं नाम्ना सुप्रसिद्धं लोके। अत्र शीर्षिकया एव निर्दिष्टं वर्तते यदिदं अष्टश्लोकानां संकलनमिति। इयञ्च व्याख्यानमाला श्री श्रील सनातन गोस्वामी वर्येण विरचित दिग्दर्शिनी टीका अपि च गोपालभट्ट गोस्वामी वर्येण विरचित हरिभक्तिविलास इति टीका द्वयाधारेण प्रवर्तते। आदौ प्रथमः श्लोकः। नमामीश्वरं सच्चिदानन्दरूपं लसत्कुण्डलं गोकुले भ्राजमानं यशोदाभियोलोखलाधावमानं परामृष्टमत्यन्ततो धृत्यगोप्या। पदविभागः अन्वयक्रमे इत्थम् ईश्वरं सच्चिदानन्दरूपं लसत्कुण्डलं गोकुले भ्राजमानं यशोदाभिया उलूखलात् धावमानम् अत्यन्ततो धृत्या गोप्या परामृष्टं नमामि इति। नमामि इत्यत्र क्रियावाचकं नमस्करोमि प्रणमामि इत्यर्थः। अस्यैव पदस्य प्रथमशब्दत्वेन प्रयोगः मङ्गलार्थमिति स्पष्टः। कीदृशं नमामि इत्यत्र अन्यपदानामन्वयः। अर्थस्तु अत्यन्तं सुलभ एव। ईश्वरं सर्वशक्तिमन्तं सच्चिदानन्दरूपं तत्त्वतः परमात्मस्वरूपम् इत्यर्थः। कुण्डलं नाम कर्णाभरणं। लसत् विलसति अर्थात् लसत्कुण्डलम् इत्यस्य कुण्डलं कर्णे आभरणत्वेन यस्य वर्तते इति अर्थः अत्र। आभरणविशेषस्य कः प्रसङ्गः अत्र इति जिज्ञासा स्यात्। सत् चित् आनन्दशब्देन यत्र तत्त्वार्थः उक्तः तत्रैव लसत्कुण्डलः इत्यनेन अत्र तेन कृत बाललीला बालक्रीडा विशेषः उच्यते। अतिचञ्चलस्य बालस्य कुण्डलानि प्रचालितान्येव भवन्ति। तदपि अग्रे उच्यते यशोदाभयात् धावमानम् इति। अत्र सच्चिदानन्दरूपोऽपि सन् अयं बालः प्राकृतिकमनुष्यशिशुरिव मातुः भयात् धावति इत्यत्र भगवतः सौलभ्यम् इति गुणविशेषः द्योच्यते। एवञ्चग्रे गोकुले रजभूमौ भ्राजमानं देदीप्यमानं तेजोमयम् इति भावः। यशोदाभिया मातुः भयात् यशोदायाः भयात् उलूखलात् उलूखलं नाम पिष्टपेषणार्थम् उपयुज्यमाना शिला उलूखलनाम्ना प्रसिद्धा। तस्मात् धाममानं पलाह्यन्तं धृत्या अतिवेगेन गोप्या यशोदया परामृष्टम् अनुधाव्यमानम् अथवा अनुधाव्य बालं सा स्पृष्टवतीति पृष्टतः। नमामि प्रणमामि आहत्य तात्पर्यं प्रथमश्लोके एव उलूखलबन्धनात् मातुः निग्रहणभयात् धावमानं तया मात्रा अनुधाव्य परामृष्टं स्पृष्टं बालम् इति एकत्र तो उक्त्वा तत्रैव लोके सर्वशक्तिमन्तम् ईश्वरमिति पदेन सच्चिदानन्दरूपं गोकुले कुण्डलाभरणभूषितस्सन्नपि अर्थात् साक्षात् सर्वशक्तिमान् सच्चिदानन्दरूपं यस्य तादृशः अयं कुण्डलाभरणभूषितस्सन् भ्राजते एतादृशबालं नमामि इति भगवतः ईशित्वं सौलभ्यमिति परस्परविरुद्धगुणद्वयं श्लोकेऽस्मिन् समन्वितं भासते दामोदराष्टके प्रथमश्लोके। द्वितीयं श्लोकं
अग्रिमे भागे पश्यामः। स्वस्ति। नमामीश्वरं सच्चिदानन्दरूपं लसत्कुण्डलं गोकुले भ्रजमानं यशोदाभियोलोकलाधावमानं परामृष्टमत्यन्ततो धृत्यगोप्या यशोदाभियोलोकलाधावमानं परामृष्टमत्यन्ततो धृत्यगोप्या यशोदाभियोलोकलाधावमानं परामृष्टमत्यन्ततो धृत्यगोप्या।